पूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम् गमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम् अस्मद्कुलेश्वरं देवम् अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदाकारं शास्तारं प्रणमाम्यहम् अरुणोदयसङ्कासं नीलकुण्डिनिधारणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनम् पंचरत्नागमे तद्यो नित्यशुद्धपडेन्नरः तस्य प्रसन्नो भगवान् शासितावस्ति मानसे आण्ये सवंसतिलकं भारतकेलिविग्रहम् आपत्राणपरं देवं शास्तारं प्रणमाम्यहम् भूतनाथ सदानन्द सर्वभूतदयापरा रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः అజ్ఞానముచేత తెలిసి తెలియక చేసినటువంటి సకల విధములైన తప్పు ఒప్పులను క్షమించి మన్నించి రక్షించి కాపాడుమయ్యా హరిహర పుత్ర అయ్యప్ప స్వామి ఈ పాదారవిందములే మాకు శరణం మాకు శరణం మాకు శరణం అందరూ ఇవ్వండి.